ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन
भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः
मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो
धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः।
ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः।